श्रीविष्णवे नमः। पापनाशक विष्णुस्तोत्रम्। पुष्करोवाच। विष्णवे विष्णवे नित्यं विष्णवे नमः। नमामि विष्णुं चित्तस्थ महंकारगतिं हरिं। चित्तस्थमेशमव्यक्तमनन्तम् अपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहंकारगो विष्णुर्यद् विष्णुर्मयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरिं यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णु प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वच्चित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता। जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु ममक्षयम्। शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वा कृतं मम माधव। यद्भुञ्जन् यस्वपन् तिष्ठन् गच्छन् जाग्रद् यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा। यस्वल्पमपि यतिस्थूलं कुयो निनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णो यद् पापं तत् प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम्। पापप्रणाशनं स्तोत्रं यः पठे शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमघोघानां स्तोत्रं व्रतकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ॐ श्री विष्णवे नमः। अथ श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत। जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादियोगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीविष्णवे नमः। पापनाशक विष्णुस्तोत्रम्। पुष्करोवाच। विष्णवे विष्णवे नित्यं विष्णवे नमः। नमामि विष्णुं चित्तस्थ महङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तम् अपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद् विष्णुर्मयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरिं यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णु प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वच्चित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता। जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु ममक्षयम्। शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वाकृतं मम माधव। यद्भुञ्जन् यस्वपन् तिष्ठन् गच्छन् जाग्रद् यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा। यस्वल्पमपि यतिस्थूलं कुयोनिनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णो यद् पापं तत् प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम्। पापप्रणाशनं स्तोत्रं यः पठे शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमघोघानां स्तोत्रं व्रतकृते वरं। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ॐ श्री विष्णवे नमः। अथ श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादियोगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीविष्णवे नमः। पापनाशक विष्णुस्तोत्रम्। पुष्करोवाच। विष्णवे विष्णवे नित्यं विष्णवे नमः। नमामि विष्णुं चित्तस्थमहङ्कारगतिं हरिं। चित्तस्थमेशमव्यक्तमनन्तम् अपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद् विष्णुर्मयि संस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरिं यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णु प्रणमामि परात्परम्। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वच्चित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्धातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता। जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु ममक्षयम्। शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वा कृतं मम माधव। यद्भुञ्जन् यस्वपन् तिष्ठन् गच्छन् जाग्रद् यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा। यस्वल्पमपि यतिस्थूलं कुयोनिनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णो यद् पापं तत् प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम्। पापप्रणाशनं स्तोत्रं यः पठे शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमघोघानां स्तोत्रं व्रतकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ॐ श्री विष्णवे नमः। अथ श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादियोगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे।